संस्कृतं मित्र सरलम सरसम वचः एकता मूलकं राष्ट्रे ज्ञान विज्ञान पोषकम्। नमस्कारः। वार्तावल्याः अभिनवे संस्कृत दिवस विशिष्टे च एतस्मिन् अंके भवतां सादरं स्वागतं समाचरामि। अहमस्मि लता, मया च सह अस्ति मम सहयोगी गवीश द्विवेदी। अहमपि सर्वेभ्यः दर्शकेभ्यः नमनाञ्जलिं प्रस्तौमि। दर्शकाः जानन्ति एव भवन्तः यत् वैदिककाले श्रावणी पूर्णिमा दिनात् एव वेदाध्ययनम् उत शिक्षायाः नवम सत्रं समारभते स्म। सर्वथा समुचितं प्रकाशयति। वेदाध्ययनाय योग्यानां बालानां श्रावणी पूर्णिमायामेव सर्वादौ गुरुः उपाकर्म संस्कारं समाचरति स्म, ततः च वेदाध्ययनाय उपदिशति स्म। आम्, सत्यमेव। अतः एव तु प्रावृषः अवसाने समाचर्यमाणा श्रावणी पूर्णिमा श्रावण्युपाकर्म नाम्ना अपि अभिज्ञायते। तर्हि आयान्तु दर्शकाः, संस्कृत दिवस विशिष्टाम् अद्यतनीं वार्तावलीं संस्कृत महत्वद्योतकेन सुभाषितेन एव समारभामहे। सुरस सुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। सरस व सरलता से समझी जाने वाली, लोगों के मन के भावों को जानने और उसे प्रकाशित करने वाली अमृत वाणी संस्कृत भाषा ललित शब्दों और सुंदर अर्थों के प्रयोग से सहजता से हृदय में प्रवेश करती है और अनायासी मन को भाती है। अवश्य ही संस्कृत भाषा न तो जटिल है और न ही कठिन। Sanskrit, the Amrita Vani, is easy to understand, knows and illustrates the feelings of people's minds, touches the heart easily, and resides within with the use of its beautiful words and meanings. This language spontaneously pleases the mind. Of course, Sanskrit language is neither complicated nor difficult. कार्यक्रमस्य अग्रिमं प्रवाहि वार्ता प्रभागं कः नु विस्मरेत्, यतः एतस्मिन् प्रभागे अपि अस्ति संस्कृत जगतः निदर्शनम्। दर्शकाः, तावत् देश विदेश स्तरीयाभिः घटनाभिः सहैव संस्कृत दिवसम् उपलक्ष्य सविशेषं संस्कृत जगता आश्रिताः वार्ताः अपि अद्य एतस्मिन् प्रभागे प्रसारयिष्यन्ते। तावत् प्रस्तूयन्ते प्रवाहि वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी देशद्वयस्य सफलां यात्रां सम्पाद्य बेंगलुरु नगरस्य भारतीयान्तरिक्षानुसन्धान केन्द्रं सम्प्राप्य तत्रत्य प्रमुखम् एस् सोमनाथम् इसरो इत्येतस्य चन्द्रयान सम्बद्धं दलम् अन्यान् वैज्ञानिकान् च सम्मिलितवान्। प्रधानमन्त्री घोषितवान् यद् विक्रमाख्यम् अवतारकं चन्द्रतलस्य यं भागं सर्वादौ स्पृष्टवत् स भागः शिवशक्ति पॉइंट इत्येतन्नाम्ना अभिज्ञास्यते। चन्द्रयानस्य चन्द्रतले सफलावतरणम् उद्दिश्य सर्वान् वर्धाप्य असौ अंतरिक्ष विज्ञानगतं भारतीय ज्ञान वैभवमपि सर्वान् स्मारितवान्। सदियों पहले अनुसंधान परंपरा के आर्यभट्ट, ब्रह्मगुप्त, वराहमिहिर और भास्कराचार्य जैसे ऋषि मनीषी हुए थे। सूर्य सिद्धांत जैसे ग्रंथों में भी कहा गया है, सर्वत्रैव मही गोले, सर्वत्रैव मही गोले स्वस्थानम उपरि स्थितम।
दक्षिण अफ्रीका देशस्य सफलां यात्रां सम्पाद्य प्रधानमन्त्री नरेन्द्र मोदी ग्रीस देशं सम्प्राप्तः, यत्र ग्रीस देशस्य राष्ट्रपतिपदासीना कैटरीना साकेलारोपोउलो इत्येषा प्रधानमन्त्रिणे ग्रैंड क्रॉस ऑफ द ऑर्डर ऑफ ऑनर इत्येतेन सम्मानेन अलङ्कृतवती। स्वदेश आगमनात् प्राक् प्रधानमन्त्री एथेन्स नगरे निवसन्तं प्रधानमन्त्रिणा समं मेलनार्थम् उत्साहितं च भारतीयं समुदायं सम्बोधितवान्। भारतस्य G20 समूहस्य अध्यक्षतायाः अन्तर्गतं नवदिल्ल्यां वाणिज्यं 20 इत्येतत् त्रिदिनात्मकं शिखरसम्मेलनं समारब्धम्, यत्र विभिन्नानां देशानां व्यापारमन्त्रिणः, व्यापारजगतः शीर्षनेतारः च वैश्विकस्तरे व्यवसायेन सम्बद्धेषु प्रकरणेषु विचारं समाचरन्ति। संयुक्त राज्य अमेरिकीयः प्राक्तनः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः फुल्टन काउंटी इत्याख्ये कारागारे आत्मसमर्पणं कृतवान्। तद्विरुद्धं राष्ट्रपति निर्वाचने अस्ति भ्रष्टाचारारोपः। साम्प्रतं सः प्रतिभूत्या कारागृहात् बहिः एव अस्ति। लते सद्यः प्रसारिताभिः वार्ताभिः स्पष्टं भवति यत् सकले अपि संसारे ज्ञान विज्ञान संभृतस्य संस्कृतस्य पुनः प्रतिष्ठापनाय संस्कृतप्रियाः सर्वत्र कार्यं समाचरन्ति। न केवलं संस्कृतप्रियाः एव अत्र दिशि प्रयतमानाः सन्ति, परं प्रशासनैः अपि संस्कृतस्य संस्कृतेः च संस्वाराय यथाशक्यं प्रकल्पाः समाचर्यन्ते। आम्, एतस्मिन् एव क्रमे विहारव्याजेन संस्कृतेः संज्ञानाय उत्तर प्रदेश प्रशासनेन विकसितं वेदवनाख्यम् उद्यानं यत् हि जनानाम् आकर्षण केन्द्रमस्ति। तर्हि अद्य वृत्त प्रस्तुति श्रृंखलायाम् एतद् वेदवन वैशिष्ट्य प्रकाशकम् एव वृत्तं प्रस्तुमः अत्र। दृश्यावली अस्ति एषा उत्तरप्रदेशस्य नोएडा इत्यत्र स्थितस्य वेदवनाख्यस्य विशेषोद्यानस्य। यदि अस्ति कश्चित् पर्यटनोत्सुकः प्रकृतिप्रेमी संस्कृत्यनुरागी च तर्हि एतस्य वेदवनस्य वैशिष्ट्येन नूनं सः आह्लादितः एव भवेत्, यतः अत्र नगरमध्ये अपि न केवलं समग्रतः उद्यानसौन्दर्यमेव दृष्टिगतं भवति, प्रत्युत सर्वप्राचीनज्ञाननिधीनां साक्षात् वेदानां तद्गतविवरणानां तन्निहितानां च विशेषतानाम् अपि पदे पदे सहजं निदर्शनं जायते। ऋषीणां नामपुरस्सरं साधारणतः तत्सम्बद्धानि अपेक्षितविवरणानि अपि अत्र आगत्य जनाः अनायासमेव ज्ञातुं प्रभवन्ति। अथ न केवलं ऋषयः अपितु भारतीयसंस्कृतेः गौरवगीतिख्यापिकाः वेदोद्धृताः ऋषिकाः अपि अत्र अपरिचितैः ज्ञातुं शक्याः एव। वस्तुतः इह अनेके जनाः नित्यशः भ्रमणेन सहैव आत्मसु भारतीयां संस्कृतिं प्रति प्रीतिम् अनुरक्तिं च वर्धयन्तः आलक्ष्यन्ते। वेदों के बारे में बुकों में पढ़ते रहते हैं किताबों में कि क्या होता है, लेकिन इसको वापस ऐसा करके जागृत कर दिया है और ये बहुत ही अच्छा है बच्चों के लिए जो इस बारे में ज़्यादा जानते नहीं हैं। सो एक ऐसा अट्रैक्शन है जो वापस हमको अपनी संस्कृति से जोड़ता है। हम लोग कई साल बाद यहाँ इंडिया शिफ्ट हुए हैं और जब हमने इसके बारे में जाना कि इस तरह से वेदवन करके कुछ बना है तो हमें जानने की जिज्ञासा हुई कि भैया हमें अपने बच्चों को भी दिखाना चाहिए। बच्चों को रियल में समझ में आएगा कि हाँ, हमारे पूर्वजों ने इतनी मेहनत की है, हमारी संस्कृति इतनी विशाल है, तभी तो उसको और दूसरे देश भी अपना रहे हैं। अवश्यम् अत्रत्यं परिवेशं प्राप्य एकैकेनापि भारतीयेन विशेषतः नववंशक्रमेण भारतीय ज्ञानवैभवम् अनायासमेव आत्मसात् कर्तुं शक्यम् इति अस्मत्समक्षं यदृच्छया एव प्रमाणितमपि जातम्। ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकं बन्धनात् मृत्युमुक्षीयमामृतात्। वस्तुतः संस्कार संपन्नायाः ज्ञान विज्ञानान्वितायाः भारतीय सनातन संस्कृतेः गौरवभूतानां वेदानां वैशिष्ट्य निरूपणम् अत्र उद्याने प्रतिपदं तु जायते एव, तथापि प्रतिसायम् इह परिसरे एव वेदवनं विशेषतः अन्वर्थयति, जनान् च आकर्षयति अत्याधुनिक प्रविधि साहाय्य समन्वितं प्रदर्शनी मात्रम्।
एतस्मिन् हि वेदवने न केवलं ज्ञानप्रेमैव पदे पदे प्रदर्शितम् आलक्ष्यते, प्रत्युत प्रकृतिं प्रति अनुरागवर्धनमपि अत्र सर्वथा सहजम्। विविधौषधानां पादपानां च सनाम अत्रत्या उपस्थितिः अपि जनान् प्रकृतिं प्रति सदैव कृतज्ञतायै प्रबोधयन्ति प्रतिभाति। नूनं वेदानां वैशिष्ट्यनिरूपणपुरस्सरम् अत्र्यगस्त्य विश्वामित्रादीनां ऋषीणां ऋषिकादीनां च स्मारकैः सज्जम् एतद्धि वेदवनम् उद्यानमात्र स्वरूपमेव परिवर्त्य साम्प्रतं भारतीय सनातन संस्कृतेः सन्दर्शमात्रत्वं सुलभायितुं सर्वसमक्षं राजते इति ध्रुवम्। वार्तावलीवृत्तं डीडी न्यूज़। भारतीय संस्कृतेः विनाशाय चिरकालं यावत् वैदेशिकैः सत्यपि कृते प्रयत्ने अद्य वयं संस्कृतदिवसाचरणे समर्थाः स्मः। अत्र संस्कृताय संस्कृत्यर्थं च जीवनं समर्पितानां विदुषाम् अस्ति महनीया भूमिका। सत्यं संस्कृतेः संस्कृतस्य च पुनः प्रसारं परिलक्ष्य साधितकर्मसु विद्वत्सु अन्यतमः अस्ति स्वनामधन्यः पद्मश्रीः चमुकृष्ण शास्त्रीवर्यः। संस्कृत दिवस विशिष्टे कार्यक्रमस्य संवादक्रमे अद्य नहि कश्चन अन्यः प्रत्युत चमुकृष्ण शास्त्रीवर्यः एव अस्ति अतिथित्वेन विराजमानः। आयान्तु दर्शकाः साम्प्रतं संस्कृतं भारतीय भाषाः च प्रति तदीयान् विचारान् जानीमः अग्रिमे संवाद प्रभागे। संस्कृत समुत्थानाय समर्पित जीवनाय अथ साम्प्रतं भारतीय भाषाणां संवर्धनाय दत्तचित्ताय अत्र भवते चमुकृष्ण शास्त्रीवर्याय सस्वागतं। नमः। महोदय, तत्र संस्कृतस्य नाम संस्कृतदिवसः अस्ति, तत्र दिवसविशेषाङ्कम् आश्रित्य वयम् अद्य तत्र संवादं कर्तुम् इच्छामः। अत एव मम प्रथमप्रश्नः भाषासम्बद्धः एव, यत् कथं नाम भारतीयभाषासमित्याः अध्यक्षपदवीं निभालयन् भवान् संस्कृतस्य साहाय्यं स्वीकृत्य भारतीयभाषाणां संवर्धनाय कार्यं करोति इति। संस्कृतभाषा अपि सर्वासु भारतीयभाषासु विशेषतः संविधानस्य अष्टमसूच्याः 22 भाषासु अन्यतमा भाषा अस्ति। यदा देशस्य स्वातन्त्र्यम् अभवत् तदनन्तरं भारतीयभाषाभिः प्रशासनं करणीयं चेत् सर्वभारतीयभाषासु शब्दाः विज्ञानस्य तकनीकी इत्यस्य प्रशासनस्य भाषाप्रयोगक्षेत्रस्य सर्वेषु क्षेत्रेषु प्रयोगाय आधुनिकानां वर्तमानकालिकानां शब्दानाम् आवश्यकता भवति इति कारणात् तादृशशब्दानां निर्माणाय भाई महावीर महोदयस्य नेतृत्वे केंद्रीय वैज्ञानिक एवं तकनीकी शब्दावली आयोगस्य रचना अभवत्। तदारभ्य अद्यपर्यन्तं तत्र संस्कृतशब्दानां तत्र संस्कृत आधारेण संस्कृतधातूनाम् उपयोगेन शब्दनिर्माणकार्यं प्रचलति। सो तथा सर्वभारतीयभाषासु संस्कृतशब्दाः पूर्वमपि आसन्, इदानीमपि सन्ति। यथा यथा सर्वभारतीयभाषासु समानपदावली अधिका भवति तदा सहजतया सर्वभारतीयभाषाणां परस्परम् अनुवादः अथवा जनानां परस्परम् अवगमनं सरलं भवति। सर्वभारतीयभाषाणां ध्वनिव्यवस्था, संस्कृतध्वनिव्यवस्था, वाक्यरचना समाना, शब्दप्रतिशतमपि बहु संस्कृतस्य अस्ति। अतः एवं संस्कृतनिष्ठता यदि भारतीयभाषासु आगच्छति सहजतया भाषाविकासः भवति, सर्वभारतीयभाषाणां विकासः भवति। शिक्षा मंत्रालयाधीनः भारतीय ज्ञान प्रणाली प्रभागः अस्ति। नाम यः प्रभागः भारतीयं ज्ञानपरम्परा वैभवं मन्ये पुनरुज्जीवयन् अस्ति
इति। तर्हि अहं सामान्यजनेभ्यः एवं प्रश्नं करोमि यत् भारतीयज्ञानप्रणाली कथमिव कार्यं करोति, तत्र एतस्य प्रभागस्य किं वैशिष्ट्यं नाम कार्यजातविषये। एवं शिक्षामन्त्रालयेन भारतीयज्ञानपरम्परा विभागः स्थापितः, इण्डियन् नालेज् सिस्टम् इत्यपि कथ्यते। इदानीं या नूतनशिक्षानीतिः आगता राष्ट्रीयशिक्षा NEP 2020 इति, तत्रापि सर्वत्र पाठ्यक्रमेषु स्कूल् शिक्षायाम् उच्चशिक्षायां च सर्वपाठ्यपुस्तकेषु पाठ्यक्रमेषु भारतीयज्ञानपरम्परा विषयः अपि योजनीयः इति चिन्तितं। सो एतदर्थं कार्यं कर्तुम् एषः IKS विभागः अस्ति। एतेन विभागेन देशे भिन्नभिन्नस्थानेषु शोधकेन्द्राणि स्थाप्यन्ते, शोधप्रकल्पेभ्यः अनुदानं दीयते। अद्यत्वे सर्वभारतीयज्ञानानां तत् चर्चा इतरभाषासु भवति, सेकेण्डरी सोर्सस् आधारेण भवति। प्रैमरी सोर्सस् गन्तव्यं चेत् तत्र संस्कृतस्य बहु महत्त्वं भवति, अत्यन्तम् आवश्यकता भवति। तादृशशोधकार्याय अपि च तद्विषये अधिकं तस्य एप्लिकेशन् चिन्तयितुम् एषः IKS विभागः, ज्ञानपरम्परा विभागः कार्यं करोति। नाम किञ्चित् युगानुसारं किञ्चित् निःसृतं, नाम एतेन प्रभागेन किञ्चित् निस्सारितं वा? प्रचलति, बहुविध एतादृशकार्याणि इदानीं प्रचलन्ति। अग्रिम वर्ष मासद्वयानन्तरम् एकम् अन्ताराष्ट्रीयस्तरे एकः महान् कार्यक्रमः अपि करिष्यते, यत्र एतद्विषये तत्र जालपुटमस्ति इण्डियन् नालेज् सिस्टम् इति यदि गूगल् करोति AICT जालपुटे एतस्य सर्वस्य विवरणमस्ति। इदानीम् एतदर्थं विशेषतया अहम् अपरमपि वक्तुमिच्छामि। अस्माकं पूर्वजानाम् उपलब्धिः का इति अद्यतनयुवभिः अवगन्तव्यं। तत्र अंशद्वयमस्ति। इदानीम् उदाहरणार्थं स्पीड् आफ् लैट्, प्राचीनग्रन्थेषु यत् वाल्यू उक्तमस्ति वर्तमान मॉडर्न वाल्यू द्वयमपि समानमस्ति। अथवा भूमि चन्द्रयोर्मध्ये यत् अन्तरं प्राचीनकाले यदुक्तं मॉडर्न वाल्यू समानमस्ति। इदानीम् अस्माकं पूर्वजाः एतत् सर्वं जानन्ति स्म इति कथनेन अस्माकं गर्वभावना अभिमानः भवेत्, परन्तु तावता न पर्याप्तं। तद् कथं प्राप्तवन्तः तत् मुख्यं, तस्य गवेषणं करणीयम्। अस्माकं पूर्वजाः तत् ज्ञानस्य उत्तुङ्गं कथं प्राप्तवन्तः, एतादृश अमूल्य आविष्कारान् तस्मिन् काले एव कथं ज्ञातवन्तः, तत् मेथडालजि विषयः अपि महान् विषयः। सत्यम्। आधुनिकसंसारः प्रविधिपरः अस्ति, प्रविधियुक्तः अस्ति। संस्कृतमपि आत्मानम् अद्यतनीकरोति प्रविधिमाध्यमेन, बहुविधप्रविधिमाध्यमेन। तर्हि तत्र अनुवादादिप्रणालिकाः अपि नाम बह्व्यः साम्प्रतम् आगम्यमानाः सन्ति। तर्हि एतासां प्रणालीनां वस्तुतः तत्र किम् आह्वानम् अस्ति साम्प्रतं, किं स्वरूपम् अस्ति इति विशिष्य कृपया सम्यक् एव। अद्य मार्केट् मध्ये बहुविध 7-8 टूल्स् तु सन्ति एव, भवन्तः अपि जानन्ति। अनुवादाय भाषाणां, भारतीयभाषाणां विदेशीभाषाणां वा अनुवादाय टूल्स् सन्ति। तत्र टेक्स्ट टू टेक्स्ट, टेक्स्ट टू स्पीच, स्पीच टू स्पीच, स्पीच टू टेक्स्ट इत्यादि अनुवादस्य बहवः विषयाः सन्ति। सर्वाणि टूल्स् अपि तत्र दृष्ट्या उत्तमानि सन्ति, परन्तु अस्माकम् अवलोकनानुसारं सर्वेषु एतादृशेषु तन्त्रांशेषु AICT द्वारा यत् टूल् वर्धितं तस्य नाम अनुवादिनी इति, तत् टूल् तस्य कतिचन वैशिष्ट्यानि सन्ति। मुम्बै IIT द्वारा उडान् इति एकं टूल् डेवलप् कृतं, तस्यापि कतिचन वैशिष्ट्यानि सन्ति। विशेषतया इदानीम् आशयः एवमस्ति, संस्कृतज्ञानम् अस्माकम् अत्र कर्तव्यं किम् इत्युक्ते, वर्तमानकाले तु अनुवादः यः प्रचलति तन्त्रांशेन, तत्र मध्यवर्ती भाषारूपेण आङ्ग्लभाषा अस्ति। इदानीं संस्कृततः कन्नड, कन्नडतः मराठी किमपि अनुवादं करणीयं चेत् कन्नडतः इंग्लिश्, इंग्लिश्तः मराठी एवम् अनुवादः भवति।
इदानीं संस्कृत परन्तु इंग्लिश मध्यवर्ती भाषा यदा भवति तत्र कतिचन समस्याः सन्ति शब्दानाम् अर्थेषु भेदः भवति पुनः वाक्यरचनायां समस्या भवति इत्यादि इत्यादि वर्ड टू वर्ड ट्रांसलेशन और सेंटेंस टू सेंटेंस ट्रांसलेशन पैसेज टू पैसेज ट्रांसलेशन सर्वत्र कतिचन एते विषयाः सन्ति पुनः अद्य तु AI टेक्नोलॉजी माध्यमेन यदा एतत् कुर्वन्ति पब्लिक डोमेन मध्ये या शब्दावली अस्ति तदेव अधिकतया स्वीकृत्य एतत् करोति इत्यादि केचन विषयाः सन्ति तत्र स्पर्धाह्वानानि चैलेंजस् इति तत्र अस्माकं कृते संस्कृतज्ञानां कृते कश्चन महान् अवसरः अस्ति संस्कृतं मध्यवर्ती भाषारूपेण एतत् कर्तुम् अत्र संस्कृतज्ञैः अत्यन्त महत्वपूर्ण भूमिका सक्रिय कार्यं करणीयं संस्कृतमाध्यमेन एतेषाम् अनुवादः इति अपि च संस्कृतशब्दावली प्रतिशतवर्धनम् इति कथनस्य तात्पर्यम् एतदस्ति अनुवादकानाम् अग्रिमवर्षेषु महान् अवसरः अस्ति संस्कृतज्ञाः उत्तम अनुवादकाः भवितुम् अर्हन्ति संस्कृतज्ञानां कृते महत् एक जॉब अपॉर्चुनिटी अस्ति अत्र शिक्षकसंख्यायाः तु सीमितता अस्ति लक्ष अनुवादकानाम् अग्रे आवश्यकता भविष्यति तत्र संस्कृतज्ञानां महान् अवसरः अस्ति अन्तिमः प्रश्नः मम यत् संस्कृतदिवसः अस्ति तत्र विशेषाङ्कः अपि अस्माभिः नाम इदानीं प्रसार्यमाणः तर्हि अत्र संस्कृताय नाम भवदपेक्षया कः स्यात् विशेषसन्देशप्रदानाय समर्थः एकं तु संस्कृतज्ञैः संस्कृतेन व्यवहारः करणीयः कुत्र गृहे कार्यालये समाजजीवने राष्ट्रजीवने वाणिज्यक्षेत्रे कार्यालये राष्ट्रजीवनस्य सर्वक्षेत्रेषु संस्कृतं पुनः व्यवहारपथे आनेतव्यं चेत् तदर्थं साहित्यिकसंस्कृतं प्रौढसंस्कृतं सामान्यजनानां व्यवहाराय भवितुं नार्हति लोकभाषायाः शास्त्रीयकाव्यभाषायाः मध्ये किञ्चन सेतुरूपेण सरलमानकसंस्कृतस्य प्रयोगः करणीयः प्रथमः विषयः द्वितीयविषयः संस्कृतज्ञैः संस्कृत अनुरागिभिः अस्माभिः स्वयं बहुषु विषयेषु प्रयत्नः करणीयः अन्ये केपि किमपि गूगल संस्था माइक्रोसॉफ्ट संस्था किमपि संस्कृताय करोति इति अपेक्षा न करणीया तदपेक्षापेक्षया वयं संस्कृताय किं कुर्याम इति राज्यसर्वकारः अथवा केन्द्रसर्वकारः संस्कृताय करोतु तेन न भवति जनमानसिकता परिवर्तनं कार्यं जनैः करणीयं भवति संस्थाभिः करणीयं भवति संस्कृतज्ञैः अस्माभिः सर्वैः संस्कृत अनुरागिभिः ग्रन्थ मध्ये केवलम इंस्टिट्यूशन चतुर वाल्स मध्ये केवलम एतद् न भवितव्यम् अस्माभिः समाज मध्ये कार्यं करणीयं संस्कृतं व्यापकं करणीयं तदा संस्कृतस्थ ज्ञानं सर्वान् अपि प्राप्नोति। महोदयः अत्र भवता वार्तावल्यै समयः कल्पितः तदर्थं बहुशः धन्यवादाः सन्तु नमो नमः। संस्कृतस्य प्रसाराय संस्कृतविदुषां तु अस्ति अतुलनीया भूमिका परं संगीतज्ञाः अपि एतद्दिशि सर्वात्मना प्रयतमानाः सन्ति। भवान् वेदिका कार्टून इति यूट्यूब वाहिन्यां प्रसार्यमाणानां मनोहराणां संस्कृतगीतानां चलच्चित्रविषये वदति। आम् तथा एव दर्शकाः संगीतक्रमेण संस्कृतावबोधनम् उद्दिश्य वेदिका कार्टून इत्येतस्याः यूट्यूब वाहिन्याः कार्यं नूनमेव प्रशंसनीयम्।
दर्शकाः, संस्कृतदिनविशिष्टः एषः वार्तावल्याः अङ्कः अधुना समापनसमयं सूचयति। कार्यक्रमः कथमिव भवतां कृते प्रियङ्करः सिद्धः इति अवश्यं सूचयन्तु। तावत् पुनरेकवारं संस्कृतदिवसस्य शुभकामनाभिः सह इतः अङ्कसमापनं सङ्घोषयामः। नमो नमः। सत्यं शिवं सुन्दरम्